सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। नारायण अखिलगुरो भगवन्नमस्ते। नमस्ते। दशकम् 18 पृथुचक्रवर्तिचरितम्। जातस्य ध्रुवकुल एव। जातस्य ध्रुवकुल एव। तुङ्गकीर्तेः। तुङ्गकीर्तेः। जातस्य ध्रुवकुल एव। जातस्य ध्रुवकुल एव। तुङ्गकीर्तेः। तुङ्गकीर्तेः। अङ्गस्य व्यजनिसुतस्। अङ्गस्य व्यजनिसुतस्। सवेन नामा। सवेन नामा। अङ्गस्य व्यजनिसुतस्। अङ्गस्य व्यजनिसुतस्। सवेन नामा। सवेन नामा। तद्दोषव्यथितमतिस्। तद्दोषव्यथितमतिस्। सराजवर्यः। सराजवर्यः। तद्दोषव्यथितमतिस्। तद्दोषव्यथितमतिस्। सराजवर्यः। सराजवर्यः। त्वत्पादे विहितमना। त्वत्पादे विहितमना। वनं गतोऽभूत्। वनं गतोऽभूत्। त्वत्पादे विहितमना। त्वत्पादे विहितमना। वनं गतोऽभूत्। वनं गतोऽभूत्। जातस्य ध्रुवकुल एव तुङ्गकीर्तेः। जातस्य ध्रुवकुल एव तुङ्गकीर्तेः। अङ्गस्य व्यजनिसुतः सवेन नामा। अङ्गस्य व्यजनिसुतस्य सवेन नामा। तद्दोषव्यथितमतिः सराजवर्यः। तद्दोषव्यथितमतिः स राजवर्यः। त्वत्पादे विहितमना वनं गतोऽभूत्। त्वत्पादे विहितमना वनं गतोऽभूत्। जातस्य ध्रुवकुल एव तुङ्गकीर्तेः। अङ्गस्य व्यजनिसुतः सवेन नामा। तद्दोषव्यथितमतिः सराजवर्यः। त्वत्पादे विहितमना वनं गतोऽभूत्। पापोऽपि क्षितितल। पापोऽपि क्षितितल। पालनाय वेनः। पालनाय वेनः। पापोऽपि क्षितितल। पापोऽपि क्षितितल। पालनाय वेनः। पालनाय वेनः। पौराद्यैरुपनिहितः। पौराद्यैरुपनिहितः। कठोरवीर्यः। कठोरवीर्यः। पौराद्यैरुपनिहितः। पौराद्यैरुपनिहितः। कठोरवीर्यः। कठोरवीर्यः। सर्वेभ्यो निजबलमेव। सर्वेभ्यो निजबलमेव। सम्प्रशंसन्। सम्प्रशंसन्। सर्वेभ्यो निजबलमेव। सर्वेभ्यो निजबलमेव। सम्प्रशंसन्। सम्प्रशंसन्। भूचक्रे तव यजनन्। भूचक्रे तव यजनन्। अनयं न्यरौत्सीत्। अनयं न्यरौसीत्। भूचक्रे तव यजनन्। भूचक्रे तव यजनन्। अनयं न्यरौसीत्। अनयं न्यरौसीत्। पापोऽपि क्षितितलपालनाय वेनः। पापोऽपि क्षितितलपालनाय वेनः। पौराद्यैरुपनिहितः कठोरवीर्यः। पौराद्यैरुपनिहितः कठोरवीर्यः। सर्वेभ्यो निजबलमेव सम्प्रशंसन्। सर्वेभ्यो निजबलमेव सम्प्रशंसन्। भूचक्रे तव यजनन् अनयं न्यरौत्सीत्। भूचक्रे तव यजनन् अनयं न्यरौषीत्। पापोऽपि क्षितितलपालनाय वेनः। पौराद्यैरुपनिहितः कठोरवीर्यः। सर्वेभ्यो निजबलमेव सम्प्रशंसन्। भूचक्रे तव यजनन् अनयं न्यरौत्सीत्। सम्प्राप्ते हितकथ। सम्प्राप्ते हितकथ। नायतापसौघे। नायतापसौखे। सम्प्राप्ते हितकथ। सम्प्राप्ते हितकथ। नायतापसौघे। नायतापसौखे। मत्तोऽन्यो भुवनपतिर्। मत्तोऽन्यो भुवनपतिर्। न कश्चनेति। न कश्चनेति। मत्तोऽन्यो भुवनपतिर्। मत्तोऽन्यो भुवनपतिर्। न कश्चनेति। न कश्चनेति। तन्निन्दावचनपरो। तन्निन्दावचनपरो। मुनीश्वरैस्तैः। मुनीश्वरैस्तैः। तन्निन्दावचनपरो। त्वन्निन्दावचनपरो। मुनीश्वरैस्तैः। मुनीश्वरैस्तैः। शापाग्नौ शलभदशां। शापाग्नौ शलभदशां। अनायिवेनः। अनायिवेनः। शापाग्नौ शलभदशां। शापाग्नौ शलभदशां। अनायिवेनः। अनायिवेनः। सम्प्राप्ते हितकथनाय तापसौघे। सम्प्राप्ते हितकथनाय तापसौघे। मत्तोऽन्यो भुवनपतिर्न कश्चनेति। मत्तोऽन्यो भुवनपतिर्न कश्चनेति। तन्निन्दावचनपरो मुनीश्वरैस्तैः। तन्निन्दावचनपरो मुनीश्वरैस्तैः। शापाग्नौ शलभदशामनायिवेनः। शापाग्नौ शलभदशामनायिवेनः। सम्प्राप्ते हितकथनाय तापसौघे। मत्तोऽन्यो भुवनपतिर्न कश्चनेति। तन्निन्दावचनपरो मुनीश्वरैस्तैः। शापाग्नौ शलभदशाम् अनायिवेनः। तन्नाशात् खलजनभीरु। तन्नाशात् खलजनभीरु। उखैर्मुनीन्द्रैः। उखैर्मुनीन्द्रैः। तन्नाशात् खलजनभीरु। तन्नाशात् खलजनभीरु। उखैर्मुनीन्द्रैः। उखैर्मुनीन्द्रैः। तन्मात्रा चिरपरी। तन्मात्रा चिरपरी। रक्षिते तदङ्गे। रक्षिते तदङ्गे। तन्मात्रा चिरपरी। तन्मात्रा चिरपरी। रक्षिते तदङ्गे। रक्षिते तदङ्गे। त्यक्ताघे परिमथिता। त्यक्ताघे परिमथिता। दयोरुदण्डात्। दयोरुदण्डात्। त्यक्ताघे परिमथिता। त्यक्तागे परिमदिता। तयोरुदण्डात्। दयोरुदण्डात्। दोर्दण्डे परिमथिते। दोर्दण्डे परिमदिते। त्वमाविरासीः। त्वमाविरासीः। दोर्दण्डे परिमथिते। दोर्दण्डे परिमदिते। त्वमाविरासीः। त्वमाविरासीः। तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः। तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः। तन्मात्रा चिरपरिरक्षिते तदङ्गे। तन्मात्रा चिरपरिरक्षिते तदङ्गे। त्यक्ताघे परिमथिता दयोरुदण्डात्। त्यक्ताघे परिमथिता दयोरुदण्डात्। दोर्दण्डे परिमथिते त्वमाविरासीः। दोर्दण्डे परिमदिते त्वमाविरासीः। तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः। तन्मात्रा चिरपरिरक्षिते तदङ्गे। त्यक्ताघे परिमथिता दयोरुदण्डात्। दोर्दण्डे परिमथिते त्वमाविरासीः। विख्यातः पृथुरिति। विख्यातः पृथुरिति। तापसोपदिष्टैः। तापसोपदिष्टैः। विख्यातः पृथुरिति। विख्यातः पृथुरिति। तापसोपदिष्टैः। तापसोपदिष्टैः। सूताद्यैः परिणुत। सूताद्यैः परिणुत। भावि भूरि वीर्यः। भावि भूरि वीर्यः। सूताद्यैः परिणुत। सूताद्यैः परिणुत। भावि भूरि वीर्यः। भावि भूरि वीर्यः। वेणार्त्या कबलित। वेणार्त्या कबलित। सम्पदं धरित्रीं। सम्पदं धरित्रीं। वेणार्त्या कबलित। वेणार्त्या कबलित। सम्पदं धरित्रीं। सम्पदं धरित्रीं। आक्रान्तां निजधनुषा। आक्रान्तां निजधनुषा। समामकार्षीः। समामकार्षीः। आक्रान्तां निजधनुषा। आक्रान्तां निजधनुषा। समामकार्षीः। समामकार्षीः। विख्यातः पृथुरिति तापसोपदिष्टैः। विख्यातः पृथुरिति तापसोपदिष्टैः। सूताद्यैः परिणुत भावि भूरि वीर्यः। सूताद्यैः परिणुत भावि भूरि वीर्यः। वेणार्त्या कबलित सम्पदं धरित्रीं। वेणार्त्या कबलित सम्पदं धरित्रीं। आक्रान्तां निजधनुषा समामकार्षीः। आक्रान्तां निजधनुषा समामकार्षीः। विख्यातः पृथुरिति तापसोपदिष्टैः। सूताद्यैः परिणुत भावि भूरि वीर्यः। वेणार्त्या कबलित सम्पदं धरित्रीं। आक्रान्तां निजधनुषा समामकार्षीः। भूयस्तां निजकुल। भूयस्तां निजकुल। मुख्यवत्सयुक्तैः। मुख्यवत्सयुक्तैः। भूयस्तां निजकुल। भूयस्तां निजकुल। मुख्यवत्सयुक्तैः। मुख्यवत्सयुक्तैः। देवाद्यै समुचित। देवाद्यै समुचित। चारुभाजनेषु। चारुभाजनेषु। देवाद्यै समुचित। देवाद्यै समुचित। चारुभाजनेषु। चारुभाजनेषु। अन्नादीन्यनभिलषितानि। अन्यादीन्यभिलषितानि। यानि तानि। यानि तानि। अन्नादीन्यनभिलषितानि। अन्यादीन्यभिलषितानि। यानि तानि। यानि तानि। स्वच्छन्दं सुरभितनुं। स्वच्छन्दं सुरभितनुं। अदूदुहस्त्वं। अदूदुहस्तं। स्वच्छन्दं सुरभितनुं। स्वच्छन्दं सुरभितनुं। अदूदुहस्त्वं। अदूदुहस्त्वं। भूयस्तां निजकुलमुख्यवत्सयुक्तैः। भूयस्तां निजकुलमुख्यवत्सयुक्तैः। देवाद्यै समुचितचारुभाजनेषु। देवाद्यै समुचितचारुभाजनेषु। अन्नादीन्यनभिलषितानि यानि तानि। अन्नादीन्यभिलषितानि यानि तानि। स्वच्छन्दं सुरभितनुमधूदुहस्त्वं। स्वच्छन्दं सुरभितनुं अदूदुहस्तं। भूयस्तां निजकुलमुख्यवत्सयुक्तैः। देवाद्यै समुचितचारुभाजनेषु। अन्नादीन्यनभिलषितानि यानि तानि। स्वच्छन्दं सुरभितनुमदूदुहस्त्वम्। आत्मानं यजति मखैः। आत्मानं यजति मगैः। त्वयि त्रिधामन्। त्वयि त्रिधामन्। आत्मानं यजति मखैः। आत्मानं यजति मगैः। त्वयि त्रिधामन्। त्वयि त्रिधामन्। आरब्धे शततम। आरब्धे शततम। वाजिमेधयागे। वाजिमेधयागे। आरब्धे शततम। आरब्धे शततम। वाजिमेधयागे। वाजिमेधयागे। स्पर्धालुशतमख। स्पर्धालुशतमख। एत्यनीचवेषो। एत्यनीचवेषो। स्पर्धालुशतमख। स्पर्धालुशतमख। एत्यनीचवेषो। एत्यनीचवेषो। हृत्वाश्वं तव तनयात्। हृत्वाश्वं तव तनयात्। पराजितो भूत्। पराजितो भूत्। हृत्वाश्वं तव तनयात्। हृत्वाश्वं तव तनयात्। पराजितो भूत्। पराजितो भूत्। आत्मानं यजति मखैस्त्वयि त्रिधामन्। आत्मानं यजति मखैस्त्वयि त्रिधामन्। आरब्धे शततमवाजिमेधयागे। आरप्ते शततमवाजिमेधयागे। स्पर्धालुशतमख एत्यनीचवेषो। स्पर्धालुशतमख एत्यनीचवेषो। कृत्वाश्वं तव तनयात् पराजितोऽभूत्। कृत्वा त्वं तव तनयात् पराजितोऽभूत्। आत्मानं यजति मखैस्त्वयि त्रिधामन्। आरब्धे शततमवाजिमेधयागे। स्पर्धालुशतमख एत्यनीचवेषो। हृत्वाश्वं तव तनयात् पराजितोऽभूत्। देवेन्द्रं मुहुरिति। देवेन्द्रं मुहुरिति। वाजिनं हरन्तौ। वाजिनं हरन्तौ। देवेन्द्रं मुहुरिति। देवेन्द्रं मुहुरिति। वाजिनं हरन्तौ। वाजिनं हरन्तौ। वह्नौ तं मुनिवर। वह्नौ तं मुनिवर। मण्डले जुहूषौ। मण्डले जुहूषौ। वह्नौ तं मुनिवर। वह्नौ तौ मुनिवर। मण्डले जुहूषौ। मण्डले जुहूषौ। रुन्धाने कमलभवे। रुन्धाने कमलभवे। क्रतो समाप्तौ। क्रतो समाप्तौ। रुन्धाने कमलभवे। रुन्धाने कमलभवे। क्रतो समाप्तौ। क्रतो समाप्तौ। साक्षात् त्वं मधुरिपु। साक्षात् त्वं मधुरिपु। मैक्षता स्वयं स्वं। मैक्षता स्वयं स्वं। साक्षात् त्वं मधुरिपो। साक्षात् त्वं मधुरिपो। मैक्षता स्वयं स्वं। मैक्षता स्वयं स्वं। देवेन्द्रं मुहुरिति वाजिनं हरन्तौ। देवेन्द्रं मुहुरिति वाजिनं हरन्तौ। वह्नौ तं मुनिवरमण्डले जुहूषौ। वह्नौ तं मुनिवरमण्डले जुहूषौ। रुन्धाने कमलभवे क्रतो समाप्तौ। रुन्धाने कमलभवे क्रतो समाप्तौ। साक्षात् त्वं मधुरिपुमैक्षता स्वयं स्वं। साक्षात् त्वं मधुरिपुमैक्षतां स्वयं स्वं। देवेन्द्रं मुहुरिति वाजिनं हरन्तौ। वह्नौ तं मुनिवरमण्डले जुहूषौ। रुन्धाने कमलभवे क्रतो समाप्तौ। साक्षात् त्वं मधुरिपुमैक्षता स्वयं स्वं। तद्दत्तं वरमुपलभ्य। तद्दत्तं वरमुपलभ्य। भक्तिमेकां। भक्तिमेकां। तद्दत्तं वरमुपलभ्य। तद्दत्तं वरमुपलभ्य। भक्तिमेकां। भक्तिमेकां। गङ्गान्ते विहितपदः। गङ्गान्ते विहितपदः। कदापि देव। कदापि देव। गङ्गान्ते विहितपदः। गङ्गान्ते विहितपदः। कदापि देव। कदापि देव। सत्रस्थं मुनिनिवहं। सत्रस्थं मुनिनिवहं। हितानि शंसन्। हितानि शंसन्। सत्रस्थं मुनिनिवहं। सत्रस्थं मुनिनिवहं। हितानि शंसन्। हितानि शंसन्। ओक्षिष्टासनकमुखान्। ओक्षिष्टासनकमुखान्। मुनीन् पुरस्तात्। मुनीन् पुरस्तात्। ओक्षिष्टासनकमुखान्। ओक्षिष्टासनकमुखान्। मुनीन् पुरस्तात्। मुनीन् पुरस्तात्। तद्दत्तं वरमुपलभ्य भक्तिमेकाम्। तद्दत्तं वरमुपलभ्य भक्तिमेकाम्। गङ्गान्ते विहितपदः कदापि देव। गङ्गान्ते विहितपदः कदापि देव। सत्रस्थं मुनिनिवहं हितानि शंसन्। सत्रस्थं मुनिनिवहं हितानि शंसन्। ओक्षिष्टासनकमुखान् मुनीन् पुरस्तात्। ओक्षिष्टासनकमुखान् मुनीन् पुरस्तात्। तद्दत्तं वरमुपलभ्य भक्तिमेकाम्। गङ्गान्ते विहितपदः कदापि देव। सत्रस्थं मुनिनिवहं हितानि शंसन्। ओक्षिष्टासनकमुखान् मुनीन् पुरस्तात्। विज्ञानं सनकमुखो। विज्ञानं सनकमुखो। दितं दधानः। दितं ददानः। विज्ञानं सनकमुखो। विज्ञानं सनकमुखो। दितं दधानः। दितं ददानः। स्वात्मानं स्वय। स्वात्मानं स्वय। मगमो वनान्तसेवी। मगमो वनान्तसेवी। स्वात्मानं स्वय। स्वात्मानं स्वय। मगमो वनान्तसेवी। मगमो वनान्तसेवी। तत्तादृक्पृथुवपुरीश। तत्तादृक्पृथुवपुरीश। सत्वरं मे। सत्वरं मे। तत्तादृक्पृथुवपुरीश। तत्तादृक्पृथुवपुरीश। सत्वरं मे। सत्वरं मे। रोगौघं प्रशमय। रोगौघं प्रशमय। वातगेहवासिन्। वातगेहवासिन्। रोगौघं प्रशमय। रोगौघं प्रशमय। वातगेहवासिन्। वातगेहवासिन्। विज्ञानं सनकमुखोदितं दधानः। विज्ञानं सनकमुखोदितं ददानः। स्वात्मानं स्वयमगमो वनान्तसेवी। स्वात्मानं स्वयमगमो वनान्तसेवी। तत्तादृक्पृथुवपुरीश सत्वरं मे। तत्तादृक्पृथुवपुरीश सत्वरं मे। रोगौघं प्रशमय वातगेहवासिन्। रोगौघं प्रशमय वातगेहवासिन्। विज्ञानं सनकमुखोदितं दधानः। स्वात्मानं स्वयमगमो वनान्तसेवी। तत्तादृक्पृथुवपुरीश सत्वरं मे। रोगौघं प्रशमय वातगेहवासिन्। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। श्री गुरुवायूरप्पा शरणं। नारायण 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 नारायण।